Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 43 श्लोका 9 भूयः अपि भूयः अपि भूयोऽपि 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 किं नु कृणुमः किं नु कृणुमः किन्नु कृणुमः किन्नु कृणुमः किन्नु कृणुमः प्रणतार्थिहारी प्रणतार्थिहारी प्रणतार्तिहारी भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव गोविन्द एव गोविन्द एव परिपालयतात् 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 सुतं नः सुतं नः सुतं नः गोविन्द एव परिपालयतात् सुतं नः गोविन्द एव परिपालयतात् सुतं नः गोविन्द एव परिपालयतात् सुतं नः भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः इति आदि इत्यादि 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 मातरपितृ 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 प्रमुखैः तदानीं प्रमुखैः तदानीं प्रमुखैस्तदानीं प्रमुखैस्तदानीं प्रमुखैस्तदानीम् इत्यादि मातरपितृप्रमुखैस्तदानीम् इत्यादि मातरपितृप्रमुखैस्तदानीम् इत्यादि मातरपितृप्रमुखैस्तदानीम् सम्प्रार्थितः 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 त्वद् अवनाय त्वद् अवनाय त्वदवनाय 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 सम्प्रार्थितस्त्वदवनाय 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 विभो त्वमेव विभो त्वमेव विभो त्वमेव विभो त्वमेव विभो त्वमेव सम्प्रार्थितस्त्वदवनाय विभो त्वमेव सम्प्रार्थितस्त्वदवनाय विभो त्वमेव सम्प्रार्थितस्त्वदवनाय विभो त्वमेव इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्ववदनाय विभो त्वमेव भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव
भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयताच्युतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव। भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयताच्युतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव। भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयताच्युतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव। भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयताच्युतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव।